स्वरूपिणौ याभ्यां विना न पश्यन्ति सिद्धा स्वान्तस्वमीश्वरम्। वन्दे बोधमयं नित्यं गुरु शङ्कर रूपिणौ यमाश्रितो हिवक्रोऽपि चन्द्रः सर्वत्र वन्द्यते। सीताराम गुणग्राम पुण्यारण्य विहारिणौ वन्दे विशुद्ध विज्ञानौ कवीश्वरः कपीश्वरौ। उद्भव स्थिति संहार कारिणीं क्लेशहारिणीं सर्वश्रेयस्करीं सीतां नतोऽहं रामवल्लभां नतोऽहं रामवल्लभां नतोऽहं रामवल्लभां। यन्मायावशवर्ति विश्वमखिलं ब्रह्मादिदैवा सुरा यस्तत्त्वादिमृखैव भाति सकलं रज्जो यथा हेर्भवः। यत्पादपदमेकमेव हि भवाम्बोधिस्थितिर्षावतां वन्देऽहमतमशेषकारणपरं रामाख्यमीशं हरिं रामाख्यमीशं हरिं रामाख्यमीशं हरिं। श्यावर रामचंद्र की जय, हनुमान जी महाराज की जय, बागेश्वर धाम।